ગુરુજનો, મહેમાનશ્રીઓ અને મારા વાલા મિત્રો, આપ સૌને મારા નમસ્કાર. આજે પ્રજાસત્તાક દિન હું સંસ્કૃતમાં થોડું જણાવવા માંગુ છું. अस्माकं देश सप्तचत्वारिंशत् वर्षाधिकं तमस्य वर्ष अगस्त मासस्य 15 दिनांके स्वातंत्र्यम् अभवत्, परन्तु तदानीं अस्य किमपि स्वकीयं संविधानम् आसीत्. अन्तः डॉक्टर राजेंद्र प्रसाद महोदय नाम अध्यक्ष संविधानं निर्माणे एकस्य प्रसिद्ध स्थापना अभवत्. यदा संविधानं निर्माण कार्य समाप्त अभवत् तदा संविधानम् अधिकृत्य देशे एक नवा वस्त्राधिकीन तमे वर्षे जनवरी मासस्य षड्विंशति भारत देश भूत्वा राष्ट्रमिति घोषितवन्त. अंत दिवस बहुत महत्वपूर्ण विद्यते. अस्मिन् दिवस सर्वसु शिक्षण संस्थासु ध्वजोत्तोलनं विविध कार्यक्रम आयोजन्ते, राष्ट्रगानं गीयते, मिष्टान्नादिनं च क्रियते. सर्वेषु अद्भुत आनन्द देशभक्ति स्वच्छ दृश्यते. अस्मिन् दिवस अयम उत्सव दिल्ली नगरे मेहता उल्लासे च असे मान्यता. अस्मिन् दिवस राष्ट्रपती राष्ट्रस्य नाम्ना संदेश प्रभावित असतो. जय हिंद, जय भारत.